శ్రీ గురుభ్యో నమః. శ్రీ మాత్రే నమః. శ్రీ రేణుకా హృదయం. స్కంద ఉవాచ భగవన్ దేవ దేవేశ పరమేశ శివాపతే రేణుకా హృదయం గుహ్యం కథయస్వ ప్రసాదతః. శివ ఉవాచ శృణు షణ్ముఖ వక్ష్యామి రేణుకా హృదయం పరం జపేద్యో హృదయం నిత్యం తస్య సిద్ధిః పదే పదే. రేణుకా హృదయస్యాస్య ఋషిరానందభైరవः ఛందో భృద్విరాట్ ప్రోక్తం దేవతా రేణుకా పరా క్లీం బీజం కామదా శక్తిర్మహామాయేతి కీలకం సర్వాభీష్టఫలప్రాప్త్యై వినియోగ ఉదాహృతः. ॐ క్లీమిత్యంగుష్టాదిహృదయాదిన్యాసం కృత్వా ధ్యానం ధ్యాయేన్నిత్యమపూర్వవేషలలితాం కందర్పలావణ్యదాం దేవీం దేవగణైరుపాస్య చరణాం కారుణ్యరత్నాకరాం లీలావిగ్రహణీం విరాజితభుజాం సచ్చంద్రహాసదిభిర్భక్తానందవిధాయినీం ప్రముదితాం నిత్యోత్సవాం రేణుకాం. ఆనందభైరవ ఉవాచ ॐ नमो रेणुकायै सर्वभूतिदायै सर्वकर्त्यै सर्वहन्त्र्यै सर्वपालिन्यै सर्वार्थदात्र्यै सच्चिदानन्दरूपिण्यै एकलायै कामाक्ष्यै कामदायिन्यै भर्गायै भर्गरूपिण्यै भगवत्यै सर्वेश्वर्त्यै एकवीरायै वीरवन्दितायै वीरशक्त्यै वीरमोहिन्यै वीरसुवेश्यै ह्रीङ्कारायै क्लीङ्कारायै वाग्भवायै ऐङ्कारायै ओङ्कारायै श्रीङ्कारायै दशार्णायै द्वादशार्णायै षोडशार्णायै त्रिबीजकायै त्रिपुरायै त्रिपुरहरवल्लभायै कात्यायिन्यै योगिनीगणसेवितायै चामुण्डायै मुण्डमालिन्यै भैरवसेवितायै भीतिहरायै भवहारिण्यै कल्याण्यै कल्याणदायै नमस्ते नमस्ते नमस्ते. नमो नमः कामुककामदायै नमो नमो भक्तदयाघनायै नमो नमः केवलकेवलायै नमो नमो मोहिनी मोहदायै नमो नमः कारणकारणायै नमो नमो शान्तिरसान्वितायै नमो नमः मङ्गलमङ्गलायै नमो नमो मङ्गलभूतिदायै नमो नमः सद्गुणवैभवायै नमो नमः ज्ञानसुखप्रदायै नमो नमः शोभनशोभितायै नमो नमः शक्तिसमावृतायै नमः शिवायै शान्तायै नमो मङ्गलमूर्तये सर्वसिद्धिप्रदायै ते रेणुकायै नमो नमः. ललितायै नमस्तुभ्यं पद्मावत्यै नमो नमः. हिमाचलसुतायै ते रेणुकायै नमो नमः. विष्णुवक्षस्थलावासे शिववामाङ्कसंस्थिते ब्रह्माण्यै ब्रह्ममात्रे ते रेणुकायै नमोऽस्तु ते. राममात्रे नमस्तुभ्यं जगदानन्दकारिणि जमदग्निप्रियायै ते रेणुकायै नमो नमः. नमो भैरवरूपायै भीतिहन्त्र्यै नमो नमः. नमः परशुरामस्य जनन्यै ते नमो नमः. कमलायै नमस्तुभ्यं तुलजायै नमो नमः. षट्चक्रदेवतायै ते रेणुकायै नमो नमः. अहिल्यायै नमस्तुभ्यं कावेर्यै ते नमो नमः. सर्वार्थिपूजनीयायै रेणुकायै नमो नमः. नर्मदायै नमस्तुभ्यं मण्डोदर्यै नमो नमः. अद्रिसंस्थानायै ते रेणुकायै नमो नमः. त्वरितायै नमस्तुभ्यं मन्दाकिन्यै नमो नमः. सर्वमन्त्राधिदेव्यै ते रेणुकायै नमो नमः. विशोकायै नमस्तुभ्यं कालशक्त्यै नमो नमः. मधुपानोद्धतायै ते रेणुकायै नमो नमः। तोतुलायै नमस्तुभ्यं नारायण्यै नमो नमः। प्रधानगुहरूपिण्यै रेणुकायै नमो नमः। सिंहगायै नमस्तुभ्यं कृपासिद्ध्यै नमो नमः। दारिद्र्यवनदाहिन्यै रेणुकायै नमो नमः। स्तन्यदायै नमस्तुभ्यं विनाशज्ञै नमो नमः। मधुकैटभहन्त्र्यै ते रेणुकायै नमो नमः। त्रिपुरायै नमस्तुभ्यं पुण्यकीर्त्यै नमो नमः। महिषासुरनाशायै रेणुकायै नमो नमः। चेतनायै नमस्तुभ्यं वीरलक्ष्म्यै नमो नमः। कैलासनिलयायै ते रेणुकायै नमो नमः। बगलायै नमस्तुभ्यं ब्रह्मशक्त्यै नमो नमः। कर्मफलप्रदायै ते रेणुकायै नमो नमः। शीतलायै नमस्तुभ्यं भद्रकाल्यै नमो नमः। शुम्भदर्पहरायै ते रेणुकायै नमो नमः। एलाम्बायै नमस्तुभ्यं महादेव्यै नमो नमः। पीताम्बरप्रभायै ते रेणुकायै नमो नमः। एलम्बायै नमस्तुभ्यं महादेव्यै नमो नमः। पीताम्बरप्रभायै ते रेणुकायै नमो नमः। नमस्त्रिगायै रुक्मायै नमस्ते धर्मशक्तये। अज्ञानकल्पितायै ते रेणुकायै नमो नमः। कपर्धायै नमस्तुभ्यं कृपाशक्त्यै नमो नमः। वानप्रस्थाश्रमस्थायै रेणुकायै नमो नमः। विजयायै नमस्तुभ्यं ज्वालामुख्यै नमो नमः। महास्मृतिर्ज्योत्स्नायै रेणुकायै नमो नमः। नमः तृष्णायै धूम्रायै नमस्ते धर्मसिद्धये। अर्धमात्राक्षरायै ते रेणुकायै नमो नमः। नमः श्रद्धायै वार्तायै नमस्ते मेधाशक्तये। मन्त्राधिदेवतायै ते रेणुकायै नमो नमः। जयदायै नमस्तुभ्यं शूलेश्वर्यै नमो नमः। अलकापुरसंस्थायै रेणुकायै नमो नमः। नमः परायै ध्रौव्यायै नमस्ते शक्तये। ध्रुवमयै हृद्रूपायै रेणुकायै नमो नमः। नमो नमः शक्तिसमन्वितायै नमो नमः तुष्टिवरप्रदायै। नमो नमः मण्डनमण्डितायै नमो नमः मञ्जुलमोक्षदायै। श्रीशिव उवाच। इत्येवं कथितं दिव्यं रेणुकाहृदयं परं। यः पठेत् सततं विद्वान् तस्य सिद्धिः पदे पदे। राजद्वारे श्मशाने च सङ्कटे दुरतिक्रमे स्मरणाद्धृदयस्यास्य सर्वसिद्धिः प्रजायते। दुर्लभं त्रिषु लोकेषु तस्य प्राप्तिर्भवेत् ध्रुवम्। वित्तार्थी वित्तमाप्नोति सर्वार्थी सर्वमाप्नुयात्। इत्यागमसारे शिवषण्मुखसंवादे आनन्दभैरवोक्तं रेणुकाहृदयम्।